अतच्चैनं नित्यजातं नित्यं वा वन्यसेवन्तं तथा चित्तं महाबाहो नैनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते नत्तं शोचितुमर्हसि। अव्यक्तासीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तान्येव पत्रकापरिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्या आश्चर्यवच्चैनम् अन्युशृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यम् अवद्धोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि यत्त्वं शोचितुमर्हसि। स्वधर्मम् अपि च वेक्ष्य न विकम्पितुम् अर्हसि धर्म्यादियुक्ता चेयोन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारम् अपारुतं सुखिना क्षत्रिय पार्था लभन्ते युद्धमीदृशम्। अतच्चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति देवेयं सम्भावितस्य च कीर्तिर्मरणात् इत्युच्यते। भयाद्जनाद् उपरतं मन्त्यन्ते त्वा महारथा येषां च त्वां बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं न किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्षते महीं तस्मात् उत्तिष्ठ कौन्तेय विद्या कृतश्चया। सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि। येषा ते विहिता भीता सांके बुद्धिर्योगे त्विमो शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहा विक्रम नासोस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिर् एकैः कुरुनन्दना बहुशाखा हनन्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रवदन्ति अविपश्चितः वेदवादर्थः पार्थ अन्यदस्तीति वादिनः। कामात्मान स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुना भोगैश्वरी गतिं प्रति भोगैश्वरी प्रसक्तानां तया अपरिता चेतसा व्यवसायात्मिका बुद्धि समाधौ न विधीयते। त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्य सत्वस्थो नियोगक्षेम आत्मवान्। यावानत्तः उत्पाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्ये वादिका अस्ति मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गोऽस्तकर्मणि। योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते। दूरेण हेवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणम् अन्विच्य कृपणा फलहे तवः। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्।